प्रिय भक्तों, अगर आप गरीबी से तंग आ चुके हैं, अगर लाखों कोशिशों के बाद आपकी आर्थिक तंगी खत्म नहीं हो रही, तो आज का यह संदेश आपके लिए है। जब जिंदगी में मेहनत और संघर्ष के बावजूद भी हाथ खाली रह जाए तो समझ लीजिए हमें भगवान की कृपा की बहुत ज़रूरत है। आज मैं आपके लिए भगवान शनिदेव का एक ऐसा चमत्कारी मंत्र लेकर आया हूँ जिसके 108 बार श्रवण मात्र से आपकी गरीबी दूर हो सकती है। यह कोई साधारण मंत्र नहीं है। जब शनिदेव की कृपा होती है तो इंसान की किस्मत ऐसी चमकती है जो कभी सपने में ही देखा होगा वह हकीकत में बदल जाता है। इतना धन संपत्ति आता है कि संभालना मुश्किल हो जाता है। गिनते गिनते हाथ थक जाते हैं और खुशियां आपके जीवन में ऐसे बरसने लगेंगी जैसे बरसात की बौछारें। मैं ये बातें ऐसे ही नहीं कह रहा हूँ, इस मंत्र का प्रभाव मैंने खुद अपने जीवन में महसूस किया है। जब शनिदेव की कृपा हुई तो जीवन में जो भी कमी थी वह दूर हो गई। इसलिए आज सच्चे मन से पूरी श्रद्धा और विश्वास के साथ इस मंत्र का श्रवण कीजिए। यकीन मानिए आपके जीवन में ऐसा बदलाव आएगा जिसे शब्दों में नहीं बयान किया जा सकता। दोस्तों, तो आइए शनिदेव के इस दिव्य और चमत्कारी मंत्र का श्रवण करते हैं। ओम शनैश्चराय नमः। नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ओम शनैश्चराय नमः। नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ओम शनैश्चराय नमः। नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ओम शनैश्चराय नमः। नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ओम शनैश्चराय नमः। नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ओम शनैश्चराय नमः। नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ओम शनैश्चराय नमः। नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ओम शनैश्चराय नमः। नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ओम शनैश्चराय नमः। नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ओम शनैश्चराय नमः। नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ओम शनैश्चराय नमः। नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ओम शनैश्चराय नमः। नीलांजनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ शनैश्चराय नमः। नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्।